इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुनीतत्रिपाठी। आदौ मुख्याः वार्ताः। प्रधानमन्त्री नरेन्द्रमोदी दक्षिणाफ्रिकादेशस्य जोहान्सबर्ग नगरे आयोजितस्य G20 शिखर सम्मेलनस्य प्रथमं सत्रं सम्बोधितवान्। राष्ट्रपति द्रौपदी मुर्मू इत्येषा अवोचत् यत् राष्ट्रस्य विकासाय जनानां कौशलस्य बलस्य च उपयोगः अवश्यमेव करणीयम्। दिल्ल्यारक्षिबलेन पाकिस्तानस्य गुप्तचर विभागे ISI इत्यनेन सह सम्बद्धानाम् अन्ताराष्ट्रिय शस्त्र तस्कराणां समूहस्य 4 सन्दिग्धाः निगडिताः। सरदार वल्लभभाई पटेलस्य सार्धैकशततमे जन्मदिवसस्य संस्मरणे अद्य नवदिल्ल्यां केन्द्रीय मन्त्रिणा तथा भाजपेति दलस्य अध्यक्षेण JP नड्डा वर्येण सरदार एट 150 एकता मार्च यात्रां हरितध्वजं प्रदर्शितम्। अपि च गुवाहाट्याः बरसापाडा क्रिकेट क्रीडाङ्गणे भारतं विरुध्य द्वितीयान्तिमायाः क्रिकेट निकष स्पर्धायाः प्रथमे दिने दक्षिणाफ्रिका दलेन 6 क्रीडकानां हानि पुरस्सरं 47,200 धावनाङ्कानि समर्जितानि। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी दक्षिणाफ्रिकादेशस्य जोहान्सबर्ग नगरे आयोजितस्य G20 शिखर सम्मेलनस्य प्रथमं सत्रं सम्बोधितवान्। अफ्रीकादेशे प्रथमवारं G20 शिखर सम्मेलनस्य आतिथेयानन्तरं श्रीमोदी अवदत् यत् वैश्विक विकासस्य मानदण्डानां पुनरावलोकनस्य सर्वसमावेशस्य सुस्थिरतायाः च वृद्ध्यै प्राथमिकतायाः च कृते इदमेव उचितः समयः अस्ति। सः अवदत् यत् भारतस्य सभ्यतायाः मूल्यानि विशेषतः एकीकृत मानवतावादस्य सिद्धान्तः अग्रे गन्तुं सार्थकमार्गं प्रदर्शयति। प्रधानमन्त्रिणा स्वास्थ्य आपत्कालेषु प्राकृतिक आपत्सु च संयुक्तरूपेण कार्यं कुर्वन् विश्वं सुदृढं कर्तुं G20 वैश्विक स्वास्थ्य सेवा प्रतिक्रिया दलस्य निर्माणस्य प्रस्तावोऽपि प्रदत्तम्। सः अवदत् यत् तेषां प्रयासः G20 सदस्य राष्ट्राणां प्रशिक्षित चिकित्सकीय विशेषज्ञ दलानां निर्माणाय भवेत्, ये कस्यापि आपत्काले द्रुतगत्या नियोजनार्थं तत्पराः भवेयुः। मादकद्रव्याणां व्यापारस्य, मुख्यतया फेण्टानिल सदृशानां घातकपदार्थानां प्रसारस्य वर्धमानप्रतिसन्धिं निवारयितुं प्रधानमन्त्री मादकद्रव्याणां भयोत्पादनस्य नेक्सस इत्यस्य शमनार्थं G20 उपक्रमस्य प्रस्तावः प्रदत्तवान्। प्रधानमन्त्रिणा G20 अफ्रीका कौशल गुण उपक्रमस्य अपि प्रस्तावः प्रदत्तः, येन आगामि दशके अफ्रीकादेशे 10 लक्षं यावत् प्रमाणित प्रशिक्षकाः प्रशिक्षिताः भविष्यन्ति, येन स्थानीय क्षमता दीर्घकालिक विकासः च वर्धते। श्रीमोदिना G20 इत्यस्यान्तर्गतं वैश्विक परम्परागत ज्ञानसञ्चयस्य प्रस्तावोऽपि प्रदत्तम्। भारतीय ज्ञान परम्परया प्रेरितस्य अस्य उपक्रमस्य उद्देश्यम् आगामि सन्ततिं प्रति सुस्थिरं ज्ञानं प्रदानं वर्तते। राष्ट्रपतिः द्रौपदी मुर्मू इत्येषा अवोचत् यत् नागरिकाणां जीवनस्य उन्नत्यै सर्वकारः नैकानि उपायानि करोति। सावधानं दत्तवती यत् राष्ट्रस्य विकासाय जनानां कौशलस्य बलस्य च उपयोगः अवश्यमेव करणीयम्। अद्य राष्ट्रपतिः भगवतः श्री सत्यसाई बाबा वर्यस्य 100वार्षिकस्य उपलक्ष्ये पुट्टपर्थी नगरस्य प्रशान्ति निलयम् इत्यत्र विशेष सम्मेलनं सम्बोधयन्ती आसीत्। सा साई कुलवन्त सभामण्डपे श्री सत्यसाई बाबा वर्यं श्रद्धाञ्जलिं समर्पितवती। सावोचत् यत् सर्वेषां सामूहिक प्रयासेन एव 47,200तमवर्षपर्यन्तं भारतं विकसित भारतं भवितुं शक्नोति इति। भारत सरकार ऐसे अनेक कदम उठा रही है जिससे देशवासियों का जीवन सुगम और सरल हो तथा वे अपनी प्रतिभा और क्षमता का उपयोग देश के विकास में कर सके। भारत सरकार के इन प्रयासों में सभी धर्मार्थ संस्थाओं, NGOs, प्राइवेट सेक्टर्स और नागरिकों को योगदान देना चाहिए। आपका योगदान भारत को 2047 तक एक विकसित राष्ट्र बनाने के हमारे लक्ष्यों को पूरा करने में सहयोग सिद्ध होगा।
प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। दिल्ल्यारक्षिबलेन पाकिस्तानस्य गुप्तचर विभागे ISI इत्यनेन सह सम्बद्धानाम् अन्ताराष्ट्रिय शस्त्र तस्कराणां समूहस्य 4 सन्दिग्धाः निगडिताः। समन्वित कार्यक्रमे अपराध शाखया 10 अत्याधुनिकानि पिस्तौल इति भुशुण्डि अस्त्राणि प्राप्तानि, येषु तुर्कीदेशे निर्मितानि 5, चीनदेशे निर्मितानि 3 च सन्ति। अद्य नवदिल्ल्यां वार्ताहरान् सम्बोधयन् अपराध शाखायाः संयुक्त आरक्षकायुक्तः सुरेन्द्रकुमारः अवदत् यत् एते कुख्यात अपराधिभ्यः शस्त्राणाम् आपूर्तिं कुर्वन्तः आसन्। सरदार वल्लभभाई पटेल वर्यस्य सार्धैकशततमे जन्मदिवसस्य संस्मरणे अद्य नवदिल्ल्यां केन्द्रीयमन्त्रिणा तथा भाजपेति दलस्य अध्यक्षेण JP नड्डा वर्येण सरदार एट 150 एकता मार्च यात्रां हरितध्वजं प्रदर्शितम्। आयोजनं सम्बोधयन् श्रीनड्डा वर्येण उक्तं यत् सरदार पटेलस्य रिक्थं सम्मानप्रदानाय देशे सर्वत्र आयोजनानां शृङ्खलाः आयोजिताः सन्ति। श्रीनड्डा अवदत् यत् सरदार पटेलस्य जन्मस्थाने देशस्य विभिन्नप्रदेशेभ्यः 5 शोभायात्राः समागमिष्यन्ति। ततः गुजरातस्य केवडिया नगरं प्रति 10 दिवसीया पदयात्रा आरभ्यते। तेनोदीरितं यत् एकं भारतं श्रेष्ठं भारतं, विकसित भारतं, आत्मनिर्भर भारतं प्रति राष्ट्रस्य नेतृत्वं कर्तुं यूनः प्रेरयितुं सरदार पटेलाय श्रद्धाञ्जलिः अस्ति। प्रशासनं राष्ट्रिय कैडेट कोर NCC इत्यस्य सामर्थ्यं वर्धयितुं योजनां विनिर्माति। 17,20 लक्षं यावत् क्षमतायाः संवर्धनं सहैव राष्ट्रिय विकास सुरक्षयोः च योगदानं कर्तुं विविध कार्यक्रमेषु तस्य भूमिकायाः विस्तारं कर्तुं लक्ष्यं निर्धारितमस्ति। रक्षा सचिवः राजेश कुमार सिंहः 870तमस्य राष्ट्रिय कैडेट कोर दिवसस्यावसरे नवदिल्ल्यां राष्ट्रिय युद्ध स्मारके श्रद्धाकुसुमाञ्जलिं समर्पयत् एतत् प्रोक्तवान्। श्रीसिंहः अवदत् यत् एतत् जनसांख्यिकीयः लाभांशः देशस्य प्रगतेः प्रमुखा शक्तिः अस्ति। सः अवदत् यत् NCC देशस्य यूनां शक्तेः क्षमतायाः च सुदृढम् उदाहरणम् अस्ति। NCC इत्यस्य निदेशकः जनरल लेफ्टिनेंट वीरेन्द्र वत्सः प्रोक्तवान् यत् सम्पूर्णे भारते NCC इत्यस्याः संस्थायाः 700 प्रभागाः सन्ति। भारतस्य 56तमस्य अन्ताराष्ट्रिय चलच्चित्र महोत्सवस्यांशरूपेण केन्द्रीय सञ्चार विभागः देशस्य 16 राज्येषु जीवन्त लोककला प्रदर्शनानि इफ्फी इत्यत्र आनयत्। लोककलाकाराः मुक्तप्रदर्शनक्षेत्रे स्वपरम्परागत नृत्यानि, सांस्कृतिक भावान् च प्रदर्शयन्ति, येन आगन्तुकानां कृते देशस्य समृद्धपरम्परायाः दर्शनं भवेत्। विविधानां क्षेत्राणाम् उद्योगजगतः नेतारः देशे 4 श्रमसंहितानां कार्यान्वयनम् आधुनिक अर्थव्यवस्थायाः कृते आवश्यकम् इति वर्णितवन्तः। एतेन प्रयासेन औपचारिक वृत्त्यावसराणां संवर्धनं प्रवर्धयिष्यति, सामाजिक सुरक्षायाः व्याप्तिः संवर्धयिष्यति, अपि च अनुपालनं सुचारुरूपेण भविष्यति। भारतीय ट्रेड यूनियन राष्ट्रिय मोर्चा NFITU इत्यस्य अध्यक्षः डॉक्टर दिलीप जायसवालः अवदत् यत् असङ्घटितक्षेत्रे प्रायः 50 कोटि जनाः नियोजिताः सन्ति। तथा च नूतन श्रम संहितानां कार्यान्वयनेन सह तेषां न्यूनतमः आयः पूर्णतया सुनिश्चितं भविष्यति। गुवाहाट्याः वार्सापाडा क्रिकेट क्रीडाङ्गणे भारतं विरुध्य द्वितीयान्तिमायाः क्रिकेट निकष स्पर्धायाः प्रथमे दिवसे दक्षिणाफ्रिका दलेन 6 क्रीडकानां हानिः पुरस्सरं 47+200 धावनाङ्कानि समर्जितानि इति वार्ताः।